मङ्गलश्लोकः। सूर्याय महेन्द्राय पवनाय स्वयंभुवे भूतेभ्यश्चाञ्जलिं कृत्वा चकार गमने मतिम्। अयं श्लोकः वाल्मीकिरामायणग्रन्थात् स्वीकृतः। सुन्दरकाण्डस्य प्रथमसर्गस्य 8मः श्लोकः वर्तते। अन्वयः चकार इति क्रियापदं चकार इति कृ धातोः परस्मैपदी लिट् लकारः प्रथमपुरुष एकवचनं। चकार कां चकार मतिं चकार। मतिम् इत्युक्ते सङ्कल्पः। मतिं चकार कस्मिन् मतिं चकार गमने मतिं चकार। गमने इति नपुंसकलिङ्गिपदं गम् धातोः ल्युट् प्रत्ययः सप्तमी एकवचनं। कस्मिन् मतिं चकार गमने मतिं चकार। कः गमने मतिं चकार सः। सः इत्युक्ते अत्र हनुमान्। सः गमने मतिं चकार। कथं गमने मतिं चकार कृत्वा किं कृत्वा अञ्जलिं कृत्वा। तस्मै अञ्जलिं कृत्वा गमने मतिं चकार। सूर्याय महेन्द्राय पवनाय स्वयंभुवे भूतेभ्यः च अञ्जलिं कृत्वा सः गमने मतिं चकार। सूर्याय इति सृ धातोः क्यप् प्रत्ययः रवि इति अर्थः। सरति आकाशे सूर्यः अथवा लोकं सुवति प्रेरयति कर्मसु इति सूर्यः। महेन्द्रः महान् इन्द्रः देवानां देवः इति देवेन्द्रः महेन्द्रः। पवनः वायुदेवता पू पवने इत्यस्य लुट् प्रत्ययः पुनाति इति पवनः पावनं करोति शुद्धं करोति। स्वयंभूः इत्युक्ते चतुर्मुख ब्रह्म। भूतः परमेश्वरस्य शिवस्य भूतगणः। पूर्ण अन्वयः क्रमः एवं भवति। सः सूर्याय महेन्द्राय पवनाय स्वयंभुवे भूतेभ्यः च अञ्जलिं कृत्वा गमने मतिं चकार। भावार्थः सः हनुमान् सूर्याय आदित्याय महेन्द्राय इन्द्राय पवनाय वायुदेवाय स्वयंभुवे ब्रह्मणे भूतेभ्यः देवयोनिविशेषेभ्यः सर्वेभ्यः च प्रणामाञ्जलिं कृत्वा गन्तुं निश्चयम् अकरोत्। सकलविघ्ननिवारणाय यात्रायाः पूर्वम् इष्टदेवता प्रार्थना कर्तव्या इति सदाचारः श्लोकेऽस्मिन् बोधितः। सूर्याय महेन्द्राय पवनाय स्वयंभुवे भूतेभ्यश्चाञ्जलिं कृत्वा चकार गमने मतिम्। धन्यवादः।